अथ पञ्चमः सर्गः। सर्वा पूर्वमियं येषामासीत् कृत्स्ना वसुन्धरा प्रजापतिमुपादाय नृपाणां जयशालिनाम्। येषां ससगरो नाम सागरो येन खानितः 6 पुत्रसहस्राणि यं यान्तं पर्यवारयन्। इक्ष्वाकूणामिदं तेषां राज्ञां वंशे महात्मनाम्। महदुत्पन्नमाख्यानं रामायणमिति श्रुतम्। तदिदं वर्तयिष्यावः सर्वं निखिलमादितः। धर्मकामार्थसहितं श्रोतव्यमनसूयता। कोशलो नाम मुदितस्फीतो जनपदो महान्। निविष्टः सरयूतीरे प्रभूतधनधान्यवान्। अयोध्या नाम नगरी तत्रासील्लोकविश्रुता। मनुनामानवेन्द्रेण या पुरी निर्मिता स्वयम्। आयता 10 च योजनानि महापुरी। श्रीमती 3 विस्तीर्णा सुविभक्तमहापथा। राजमार्गेण महता सुविभक्तेन शोभिता। मुक्तपुष्पावकीर्णेन जलसिक्तेन नित्यशः। तां तु राजा दशरथो महाराष्ट्रविवर्धनः। पुरीमावासयामास दिवि देवपतिर्यथा। कपाटतोरणवतीं सुविभक्तान्तरापणाम्। सर्वयन्त्रायुधवतीमुषितां सर्वशिल्पिभिः। सूतमागधसम्बाधां श्रीमतीमतुलप्रभाम्। उच्चाट्टालध्वजवतीं शतघ्नीशतसङ्कुलाम्। वधूनाटकसङ्घैश्च संयुक्तां सर्वतः पुरीम्। उद्यानां रवणोपेतां महतीं सालमेखलाम्। दुर्गगम्भीरपरिखां दुर्गामन्यैर्दुरासदाम्। वाजिवारणसम्पूर्णां गोभिरुष्ट्रैः खरैस्तथा। सामन्तराजसङ्घैश्च बलिकर्मभिरावृता। नानादेशनिवासैश्च वणिग्भिरुपशोभिता। प्रासादैरत्नविकृतैः पर्वतैरिव शोभिता। कूटागारैश्च सम्पूर्णामिन्द्रस्येवामरावतीम्। चित्रामष्टापदाकारां वरनारीगणायुताम्। सर्वरत्नसमाकीर्णां विमानगृहशोभिताम्। ग्रहगाढामविच्छिद्रां समभूमौ निवेशिताम्। शालितण्डुलसम्पूर्णामिक्षुकाण्डरसोदकाम्। द्वन्द्वुभिर्मृदङ्गैश्च वीणाभिः पणवैस्तथा। नादितां भृशमत्यर्थं पृथिव्यां तामनुत्तमाम्। विमानमिव सिद्धानां तपसाधिगतं दिवि। सुनिवेशितवेश्मां तां नरोत्तमसमावृताम्। ये च बाणैर्न विध्यन्ति विविक्तमपरापरम्। शब्दवेद्यं च विततं लघुहस्ता विशारदाः। सिंहव्याघ्रवराहाणां मत्तानां नदतां वने। हन्तारो निशितैः शस्त्रैर्बलात् बाहुबलैरपि। तादृशाणां सहस्रैस्तामभिपूर्णां महारथैः। पुरीमावासयामास राजा दशरथस्तदा। तामग्निमद्भिर्गुणवद्भिरावृतान् द्विजोत्तमैर्वेदषडङ्गपारगैः। सहस्रदैः सत्यरतैर्महात्मभिर्महर्षिकल्पैर्ऋषिभिश्च केवलैः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 5मः सर्गः।